श्रीमात्रे नमः श्रीज्ञानसरस्वतीभक्तिधारास्तोत्रं विहितनमस्कारसरण्यां सुखप्रदाम् ओङ्कारपूरितनामार्चनां शुभप्रदां पुरस्कारसहितदर्शनां फलप्रदां बासरक्षेत्रदेवीं भज सरस्वती पञ्चामृताभिषेकेन कामितफलदायिकां नैवेद्यनिवेदनेन सकलार्थसाधिकां नीराजनदर्शनेन सकलार्थसाधिकां वासरक्षेत्रदेवीं भज सरस्वती तव पादाब्जस्पर्शनं पापहरणं तव कटाक्षवीक्षणं रोगनिवारणं तव मन्त्राक्षतरक्षणं शुभकरणं वासरक्षेत्रदेवीं सरस्वतीमातरं नमोस्तु वेदव्यासनिर्मितप्रतिष्ठितायै नमोऽस्तु समेतायै नमोऽस्तु अष्टतीर्थजलमहिमान्वितायै नमोऽस्तु वासरक्षेत्रे विलसितायै नमोस्तु गोदावरीतटनिवासिन्यै नमोस्तु कृपाकटाक्षस्वरूपायै नमोस्तु स्मृतिमात्रप्रसन्नायै नमोस्तु बासरक्षेत्रे विलसितायै नमोस्तु मनोहरपुष्पालङ्कृतायै नमोस्तु ज्ञानमूलायै ज्ञानगम्यायै नमोस्तु गुरुभक्तिरहस्यप्रकटितायै नमोस्तु बासरक्षेत्रे विलसितायै ै नमोस्तु मण्डलदीक्षाभिक्षामहादात्र्यै नमोस्तु महामन्त्रतन्त्रप्रवीणायै सहस्रार चक्र सहस्रारचक्रनिलयायै नमोस्तु बासरक्षेत्रे विलसितायै नमोऽस्तु सर्वपापसंहारिकायै नमोस्तु योगियोगिनिगणसंसेवितायै नमोस्तु सकलकल्याणशुभदायै नमोऽस्तु भा वासर క్షేత్రే విలసితాయే రామదాసేన విరచితమిదం పఠతే భక్తిమాన్నర విద్యా శ్రేయో విపుల సౌఖ్యం ప్రాప్నోతి శ్రీ జ్ఞాన సరస్వతి సంపూర్ణానుగ్రహ సిద్ధిరస్తు నా ఈ ప్రయత్నం మీకు నచ్చినట్లయితే భక్తి అన్లిమిటెడ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకుని మీ అభిప్రాయాలను కామెంట్స్ రూపంలో తెలియజేయండి